श्री गुरुभ्यो नमः। ओम श्री परमात्मने नमः। श्रीमन्नारायणीयं दशकं 27 कूर्मावतार वर्णनम्। दूर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदितेशशापशक्रं काक्षान्तिस्त्वदितरदेवतांशजानाम् शापेन प्रथितजरेथ निर्जरेन्दिरे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरन्तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वम् सन्धानं कृतवति दानवैः सुरौघे मन्थानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयः पयोधौ आधाय द्रुतमथ वासुकिं वरत्रां पाथोदौ विनिहितसर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः व्याजा त्वं भुजमुखे करोऽसुरारिन् क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं तुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यधिततमेषु तत्प्रियैषी प्राणैषी कमठतनुं कठोरपृष्ठाम् वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोधेः कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथमुन्निनेथ मुन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे आविश्य द्वितीयगणेऽपि सर्पराजे वैवश्वं परिशमयन्न विवृधस्तान् उद्धामभ्रमणजवोन्नमद्गिरीन्द्रा न्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्तानुनुवुरुपात्तपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात्तव किल देववारिवाहः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् कृष्ण। కూర్మావతార వర్ణనము అను 27వ దశకం సమాప్తం. ఓం నమో భగవతే వాసుదేవాయ. ఓం శ్రీ హరియే నమః. రమారమణ గోవింద గోవింద. శ్రీకృష్ణార్పణమస్తు.